श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये युद्धकाण्डे 22-तमः सर्गः। रामादिभिः दशरथदर्शनम्। एतच्छ्रुत्वा शुभं वाक्यं राघवेण सुभाषितम् इदं शुभतरं वाक्यं व्याजहारमहेश्वरः। पुष्कराक्ष महाबाहो महावक्षः परन्तपा दिष्ट्या कृतमिदं कर्म त्वया शस्त्रभृतां वर। दिष्ट्या सर्वस्य लोकस्य प्रवृद्धं दारुणं तमः अपावृत्तं त्वया संख्ये राम रावणजं भयम्। आश्वास्य भरतं दीनं कौसल्यां च यशस्विनीं कैकेयीं च सुमित्रां च दृष्ट्वा लक्ष्मणमातरम् प्राप्य राज्यम् अयोध्यायां नन्दयित्वा सुहृज्जनम् इक्ष्वाकूणां कुले वंशं स्थापयित्वा महाबला इष्ट्वा तुरगमेधेन प्राप्य चानुत्तमं यशः ब्राह्मणेभ्यो धनं दत्त्वा त्रिदिवं गन्तुमर्हसि। एष राजा विमानस्थः पिता दशरथस्तव काकुत्स्था मानुषे लोके गुरुस्तव महायशाः। इन्द्रलोकं गतः श्रीमान् त्वया पुत्रेण तारितः लक्ष्मणेन सह भ्रात्रा त्वमेनम् अभिवादय। महादेववचः श्रुत्वा काकुत्स्थः सह लक्ष्मणः विमानशिखरस्थस्य प्रणामम् अकरोत् पितुः। दीप्यमानं स्वया लक्ष्म्या विरजोऽम्बरधारिणम् लक्ष्मणेन सह भ्रात्रा ददर्श पितरं विभुः। हर्षेण महताविष्टः विमानस्थो महीपतिः प्राणैः प्रियतरं दृष्ट्वा पुत्रं दशरथस्तदा आरोप्याङ्कं महाबाहुः वरासनगतः प्रभुः बाहुभ्यां सम्परिष्वज्य ततो वाक्यं समाददे। न मे स्वर्गो बहुमतः सम्मानश्च सुरर्षिभिः त्वया रामविहीनस्य सत्यं प्रतिशृणोमि ते। अद्य त्वां निहतामित्रं दृष्ट्वा सम्पूर्णमानसं निस्तीर्णवनवासं च प्रीतिरासीत् परा मम। कैकेय्यानि चोक्तानि वाक्यानि वदतां वर तव प्रव्राजनार्थानि स्थितानि हृदये मम। त्वां तु दृष्ट्वा कुशलिनं परिष्वज्य स लक्ष्मणम् अद्य दुःखाद्विमुक्तोऽस्मि नीहारादिव भास्करः। तारितोऽहं त्वया पुत्र सुपुत्रेण महात्मना अष्टावक्रेण धर्मात्मा तारितो ब्राह्मणो यथा। इदानीं तु विजानामि यथा सौम्या सुरेश्वरैः
वधार्थं रावणस्येदं विहितं पुरुषोत्तमा। सिद्धार्था खलु कौसल्या या त्वां रामगृहं गतं वनान्निवृत्तं संहृष्टा द्रक्ष्यत्यरिनिषूदना। सिद्धार्थाः खलु ते राम नराये त्वां पुरीं गतं जलार्द्रम् अभिषिक्तं च द्रक्ष्यन्ति वसुधाधिपम्। अनुरक्तेन बलिना शुचिना धर्मचारिणा इच्छामि त्वाम् अहं द्रष्टुं भरतेन समागतम्। 14 समाः सौम्य वने निर्यापितास्त्वया वसता सीतया सार्धं लक्ष्मणेन च धीमता। निवृत्तवनवासोऽसि प्रतिज्ञा सफला कृता रावणं चरणे हत्वा देवास्ते परितोषिताः। कृतं कर्म यशः श्लाघ्यं प्राप्तं ते शत्रुसूदन भ्रातृभिः सह राज्यस्थः दीर्घमायुरवाप्नुहि। इति ब्रुवाणं राजानं रामः प्राञ्जलिरब्रवीत् कुरु प्रसादं धर्मज्ञ कैकेय्या भरतस्य च सपुत्रां त्वां त्यजामीति यदुक्ता कैकेयी त्वया। स शापः कैकेयीं घोरः सपुत्रां न स्पृशेत् प्रभो। स तथेति महाराजः रामम् उक्त्वा कृताञ्जलिं लक्ष्मणं च परिष्वज्य पुनर्वाक्यम् उवाचः। रामं शुश्रूषता भक्त्या वैदेह्या सह सीतया कृता मम महाप्रीतिः प्राप्तं धर्मफलं च ते। धर्मं प्राप्स्यसि धर्मज्ञा यशश्च विपुलं भुवि रामे प्रसन्ने स्वर्गं च महिमानं तथैव च। रामं शुश्रूष भद्रन्ते सुमित्रानन्दवर्धन रामः सर्वस्य लोकस्य शुभेष्वभिरतः सदा। ये ते सेन्द्रास्त्रयो लोकाः सिद्धाश्च परमर्षयः अभिगम्य महात्मानम् अर्चन्ति पुरुषोत्तमम्। एतत् तदुक्तमव्यक्तम् अक्षरं ब्रह्म निर्मितं देवानां हृदयं सौम्य गुह्यं रामः परन्तपः। अवाप्तं धर्मचरणं यशश्च विपुलं त्वया रामं शुश्रूषता भक्त्या वैदेह्या सह सीतया। स तथोक्त्वा महाबाहुः लक्ष्मणं प्राञ्जलिं स्थितम् उवाच राजा धर्मात्मा वैदेहीं वचनं शुभम्। कर्तव्यो न तु वैदेही मन्युस्त्यागमिमं प्रति रामेण त्वद्विशुद्ध्यर्थं कृतमेतद्धितैषिणा। न त्वं शुभ्रु समाधेया पतिशुश्रूषणं प्रति अवश्यं तु मया वाच्यं येष ते दैवतं परम्। इति प्रतिसमादिश्य
पुत्रौ सीतां तथा स्नुषाम् इन्द्रलोकं विमानेन ययौ दशरथोज्ज्वलन्। इति आर्षे श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये युद्धकाण्डे 22-तमः सर्गः।